గోవింద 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 श्रीगुरुभ्यो नमः। हरि ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। प्राचीमनो अनुप्रदिशम् प्रदिशं प्रदिशमिति प्रादिशम् प्रेहि इह विद्वान् विद्वानिति इत्याह आह देवलोकम् देवलोकमेव देवलोकमिति देवालोकम् एवैतया एतयोपावर्तते उपावर्तते क्रमध्वम् उपावर्तत इत्युपा आवर्तते क्रमध्वमग्निना अग्निना नाकम् नाकमिति इत्याह आहेमान् इमानेव एवैतया एतया लोकान् लोकान् क्रमते पृथिव्याः पृथिव्याहम् अहमुदु उदन्तरिक्षम् अन्तरिक्षमा आरुहम् अरुहमिति इत्याह आहेमान् इमानेव एवैतया एतया लोकान् लोकान् समारोहति समारोहति सुवः समारोहतीति सम् आरोहति सुपर्यन्तः यन्तो नाप अपेक्षन्ते ईक्षन्त इति इत्याह आह सुवर्गम् सुवर्गमेव सुवर्गमिति सुवर्गम् एवैतया एतया लोकान् लोकमेति एत्यग्ने अग्ने प्रेहि इह प्रथमः प्रथमो देवयताम् देवयतामिति देवयतामिति देवयताम् इत्याह आहोभयेषु उभयेष्वेव एवैतया एतया देवमनुष्येषु देवमनुष्येषु चक्षुः देवमनुष्येष्विति देवमनुष्येषु चक्षुर्दधाति दधाति पञ्चभिः पञ्चभिरधि पञ्चभिरिति पञ्चभिः अधिक्रामति क्रामति पाङ्गः पाङ्गो यज्ञः यज्ञो यावान् यावानेव एव यज्ञः यज्ञस्तेन तेन सह
सह सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमेति एति नक्तोषासा नक्तोषासेति इति पुरोनुवाक्यामनु पुरोनुवाक्यामिति पुरः अनुवाक्याम् अन्वः आह प्रत्याग्ने अग्ने सहस्राक्ष सहस्राक्षेति सहस्राक्षेति सहस्रा अक्ष इत्याह आह साहस्रः साहस्रः प्रजापतिः प्रजापतिः प्रजापतेः प्रजापतिरिति प्रजापतिः प्रजापतेराप्त्यै प्रजापतेरिति प्रजापतेः आप्त्यै तस्मै तस्मै ते विधेम विधेम वाजाय वाजाय स्वाहा स्वाहेति इत्याह आहान्नम् अन्नं वै वै वाजः वाजोन्नम् अन्नमेव एवाव अवरुन्धे रुन्धे दध्रः दध्रः पूर्णाम् पूर्णामौदुम्बरीम् औदुम्बरीगस्वयमातृण्णायाम् स्वयमातृण्णायाम् जुहोति स्वयमातृण्णायामिति स्वयम् आतृण्णायाम् जुहोत्योर्ग्वै वै दधि दध्योर्ग ऊर्गुदुम्बरः उदुम्बरोऽसौ असौ स्वयमातृण्णा स्वयमातृण्णामुष्याम् स्वयमातृण्णेति स्वयम् आतृण्णा अमुष्यामेव एवोर्जम् ऊर्जम् दधाति दधाति तस्मात् तस्मादमुतः अमुतोर्वाचीम् अर्वाचीमूर्जम् उपजीवामः जीवामस्तिसृभिः तिसृभिः साधयति तिसृभिरिति तिसृभिः साधयति त्रिवृत् त्रिवृद्वै त्रिवृदिति त्रिवृत् वा अग्निः अग्निर्यावान् यावानेव एवाग्निः अग्निस्तम् तम् प्रतिष्ठाम् गमयति प्रतिष्ठामिति प्रदिशाम् गमयति प्रेद्धः प्रेद्धो अग्ने प्रेद्धैति प्रइद्धः अग्ने दीदिः पुरः पुरो नः न इति इत्यौदुम्बरीम् औदुम्बरीमा आदधाति दधात्येषा एषा वै सूर्मी सूर्मी कर्णकावती कर्णकावत्येतया कर्णकावतीति कर्णकावती एतयाः हस्म स्म वै देवाः देवा असुराणागुं शततरुहागस्तृगुंहन्ति शततरुहानिति शततरुहान् तृगुंहन्ति यदेतया समिधमादधाति समिधमिति समिधम् आदधाति वज्रम्
आदधातीत्या दधाति वज्रमेव एवैतत् एतच्छतघ्नीम् शतघ्नीम् यजमानः शतघ्नीमिति शतघ्नीम् यजमानो भ्रातृव्याय प्रहरति हरति स्तृत्या अचम्भट्कारम् विधेम अचम्भट्कारमित्यचम्भट्कारम् विधेम ते परमे जन्मन्नग्ने अग्न इति वैकङ्गतीमा आदधाति दधाति भा एवा रुन्धेषाम् तागो सवितुर्वरेण्यस्य चित्रामिति शमीमयी शमीमयीमिति शमीमयी शान्त्या अग्निर्वा हवै वा अग्निचितम् दुहे अग्निचितमित्यग्निचितम् अग्निचिद्वा अग्निचिदित्यग्निचित् वाग्निम् दुहे तागो सवितुर्वरेण्यस्य चित्रामिति इत्याह आहैषः एष वै वा दोहस्तम् तमस्य अस्य कण्व एव श्रायसो तेन स्मैनम् एन गोंसः स दुहे यदेतया समिधमादधाति समिधमिति इदम् आदधात्यग्निचित् आदधातीत्या दधाति अग्निचिदेव अग्निचिदित्यग्निचित् एव तदग्निम् जुहे सप्त ते अग्ने समिधः सप्त समिध इति समिधः सप्त जिह्वा इति इत्याह आह सप्तैव अस्य साप्तानि प्रीणाति पूर्णया जुहोति पूर्णः पूर्ण इव हि प्रजापतिः प्रजापतिरिति प्रजापतिः प्रजापतेराप्त्यै प्रजापतेरिति प्रजापतेः आप्त्यै न्यूनया जुहोति न्यूनयेति ऊनया जुहोति न्यूनादिति ऊनात् हि प्रजापतिः प्रजापतिरिति प्रजापतिः
प्रजा असृजत प्रजा इति प्राजा असृजत प्रजानाम् प्रजानागो सृष्ट्यै प्रजानामिति प्राजानाम् सृष्ट्या अग्निः अग्निर्देवेभ्यः देवेभ्यो निलायत निलायत सः सदिशः दिशो नो प्राविशत् अविशज्जुह्वत् जुह्वन्मनसा मनसा दिशः दिशो ध्यायेत् ध्यायेद्दिग्भ्यः दिग्भ्य एव दिग्भ्य इति दिग्भ्यः एवैनम् एनमव अवरुन्धे रुन्धे दग्धा पुरस्ताज्जुहोति जुहोत्याज्येन आज्येनोपरिष्टात् तेजः तेजश्च चैव एवास्मै अस्मा इन्द्रियम् च समीची समीची दधाति समीची इति समीची दधाति द्वादशकपालः द्वादशकपालो वैश्वानरः द्वादशकपाल इति द्वादशकपालः वैश्वानरो भवति भवति द्वादशमासाः मासाः संवत्सरः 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 संवत्सर इति संवत्सरः संवत्सरोऽग्निः संवत्सर इति संवत्सरः अग्निर्वैश्वानरः वैश्वानरः साक्षादेव साक्षादिति साक्षात् एव वैश्वानरमव अवरुन्धे रुन्धे यत्प्रयाजानो याजान् कुर्यात् प्रयाजानो याजानिति प्रयाजा अनुयाजान् कुर्यात् विकस्तिः सा विकस्तिरिति विकस्तिः सा यज्ञस्य दर्विहोमम् जुहोति दर्विहोममिति दर्विहोमम् करोति यज्ञस्य प्रतिष्ठित्यै राष्ट्रम् प्रतिष्ठित्या इति प्रतिष्ठित्यै राष्ट्रम् वै वैश्वानरः वैश्वानरो विण्मरुदः मरुदो वैश्वानरगो भूत्वा मारुतान् जुहोति राष्ट्र एव विषमनु अनुबध्नाति वैश्वानरस्य श्रावयत्युपागुंषु मारुतान् उपागुंषु मारुतान् जुहोति तस्माद् राष्ट्रम् विषमति अतिवदति मारुता भवन्ति मरुदः मरुतो
वै देवानां विशः विशो देवविशेन देवविशेनैव देवविशेनेति देवविशेन एव अस्मै मनुष्यविषम् मनुष्यविषमव मनुष्यविषमिति मनुष्यविषम् अवरुन्धे रुन्धे सप्त सप्त भवन्ति भवन्ति सप्तगणा वै सप्तगणा इति सप्तगणाः वै मरुतः मरुतो गणशः गणश एव गणश इति गणशः एव विषम् विषमव अवरुन्धे रुन्धे गणेन गणेन गणम् गणमनुद्रुत्य अनुद्रुत्य जुहोति अनुद्रुत्येत्यनुद्रुत्य जुहोति विषम् विषमेव एवास्मै अस्मा अनुवर्त्मानम् करोति अनुवर्त्मानमित्यनुवर्त्मानम् करोतीति करोति वसोर्धारान् जुहोति जुहोति वसोः वसोर्मे मे धारा धारासद् असदिति इति वै वा एषा एषा हूयते हूयते घृतस्य घृतस्य वै वा एनम् एनमेषा एषा धारा धारामुष्मिन् अमुष्मिन् लोके लोके पिन्वमानोप उपतिष्ठते तिष्ठत आज्येन आज्येन जुहोति जुहोति तेजः तेजो वै वा आज्यम् आज्यम् तेजः तेजो वसोः वसोर्धारा धारा तेजसा तेजसैव एवास्मै अस्मै तेजः तेजो वा अवरुन्धे रुन्धे कामः अथो कामाः अथो इत्यथो कामा वै वै वसोः वसोर्धारा धारा कामान् कामानेव एवाव अवरुन्धे रुन्धेयम् यम् कामयेत कामयेत प्राणान् प्राणानस्य प्राणानिति प्राणान् अस्यान्नाद्यम् अन्नाद्यम् वि अन्नाद्यमित्यन्नाद्यम् विच्छिन्द्यात् छिन्द्यामिति इति विग्राहम् विग्राहम् तस्य विग्राहमिति विग्राहम् तस्य जुहुयात् जुहुयात् प्राणान् प्राणानेव प्राणानिति प्राणान् एवास्य अस्यान्नाद्यम् अन्नाद्यम् वि अन्नाद्यमित्यन्नाद्यम् विच्छिनत्ति छिनत्ति यम् कामयेत कामयेत प्राणान् प्राणानस्य प्राणानिति प्राणान् अस्यान्नाद्यम् अन्नाद्यमुसम् अन्नाद्यमित्यन्नाद्यम् सन्तनुयाम् तनुयामिति इति सन्तताम् सन्तताम् तस्य
सन्ततामिति सन्तता तस्य जुहुयात् जुहुयात् प्राणानेव प्राणानिति प्राणान् एवास्य अस्यान्नाद्यम् अन्नाद्यगुंसम् अन्नाद्यमित्यन्नाद्यम् सन्तनोति तनोति द्वादशानि जुहोति जुहोति मासाः संवत्सरः संवत्सरेण संवत्सर इति संवत्सरः संवत्सरेणैव संवत्सरेणेति संवत्सरेण एवास्मै अस्मा अन्नमव अवरुन्धे रुन्धेऽन्नम् अन्नम् च मेक्षुः अक्षुच्च च मे इति इत्याह आहैतत् एतद्वै वा अन्नस्य रूपम् रूपगो रूपेणैव अन्नमव अवरुन्धे रुन्धेऽग्निः अग्निश्च च मे आपः आपश्च च मे इति इत्याह आहैषा एषा वै वा अन्नस्य योनिः स योनिः स योनिति सा योनि अन्नमव अवरुन्धे रुन्धेऽर्धेन्द्राणि जुहोति अर्धेन्द्राणीत्यर्धा इन्द्राणि जुहोति देवता एव वा अवरुन्धे रुन्धे यत्सर्वेषामर्थमिन्द्रः प्रति तस्मादिन्द्रः इन्द्रो देवतानां भूयिष्ठभाक्तम इन्द्रम् भूयिष्ठभाक्तम इति भूयिष्ठभाक्तमः इन्द्रमुत्तरम् उत्तरमाह उत्तरमित्युदोत्तरम् आहेन्द्रियम् इन्द्रियमेव अस्मिन्नुपरिष्टाद् दधाति यज्ञायुधानि जुहोति यज्ञायुधानीति आयुधानि जुहोति यज्ञः यज्ञो वै यज्ञायुधानि यज्ञम् यज्ञायुधानीति आयुधानि यज्ञमेव अवरुन्धे अथो इत्यथो एतद्वै यज्ञस्य रूपम् रूपगो रूपेणैव एव यज्ञमव अवरुन्धे रुन्धेऽवभृतः अवभृतश्च अवभृत इत्यवभृतः च मे स्वगाकारश्च स्वगाकार इति स्वगाकारः च मे इति इत्याह स्वगाकृत्या अग्निः
स्वगाकृत्या इति स्वगाकृती अग्निश्च च मे घर्मः घर्मश्च च मे म इति इत्याह आहैतत् एतद्वै वै छन्दसा रूपम् रूपगो रूपेण वै ब्रह्मवर्चसम् ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवरुन्धे रुन्धर्ग ऋक् च मे साम साम च मे म इति इत्याह आहैतत् एतद्वै वै छन्दसा रूपम् रूपगो रूपेण रूपेणैव एव छन्दागुंसि छन्दागुस्य वा अवरुन्धे रुन्धे गर्भाः गर्भाश्च च मे वत्साः वत्साश्च च मे म इति इत्याह आहैतत् एतद्वै वै पशूनागो रूपम् रूपगो रूपेण रूपेणैव एव पशूनव अवरुन्धे रुन्धे कल्पान् जुहोत्यक्लुप्तस्य अक्लुप्तस्य क्लुप्त्यै युग्मदयुजे जुहोति युग्मदयुजे इति युग्मदु अयुजे जुहोति मिथुनत्वायोत्तरावती मिथुनत्वायेति मिथुनत्वाय उत्तरावती भवतः उत्तरावती इत्युत्तरावती भवतोऽभिक्रान्त्यै अभिक्रान्त्या एका अभिक्रान्त्या इत्यभिक्रान्त्यै एका च मे तिस्रश्च च मे म इति इत्याह आह देवछन्दसम् वै देवछन्दसमिति देवछन्दसम् वा एका च तिस्रश्च च मनुष्यछन्दसम् च तिस्रः मनुष्यछन्दसमिति मनुष्यछन्दसम् चतस्रश्च चाष्टौ च देवछन्दसम् च देवछन्दसमिति देवछन्दसम् चैव एव मनुष्यछन्दसम् च मनुष्यछन्दसमिति मनुष्यछन्दसम् चाव अवरुन्धे रुन्ध त्रयस्त्रिगुंशतो जुहोति त्रयस्त्रिगुंशत इति त्रयः त्रिगुंशतः जुहोति त्रयस्त्रिगुंशद्वै त्रयस्त्रिगुंशदिति त्रयः त्रिगुंशत् वै देवता एवाव अवरुन्धे रुन्ध अष्टाचत्वारिगुंशतो जुहोति अष्टाचत्वारिगुंशत इत्यष्टाचत्वारिगुंशतः जुहोत्यष्टाचत्वारिगुंशदक्षरा अष्टाचत्वारिगुंशदक्षरा जगति अष्टाचत्वारिगुंशदक्षरेत्यष्टाचत्वारिगुंशत् अक्षरा
जगति जागताः जागताः पशवः पशवो जगत्याम् जगत्यैव एवास्मै अस्मै पशूनवा अवरुन्धे रुन्धे वाजः वाजश्च च प्रसवः प्रसवश्च प्रसव इति प्रसवः चेति इति द्वादशम् जुहोति जुहोति द्वादशमासाः मासाः संवत्सरः संवत्सरः संवत्सरे संवत्सर इति संवत्सरः संवत्सर एव संवत्सर इति संवत्सरे एव प्रतितिष्ठति तिष्ठतीति तिष्ठति अग्निर्देवेभ्यः अपाक्रामत् अक्रामद्भागधेयम् भागधेयमिच्छमानः भागधेयमिति भागधेयम् इच्छमानस्तम् तन्देवाः देवा उपनः न आवर्तस्व वर्तस्व हव्यम् नः वहेति इति सः सोऽब्रवीत् वरम् वृणै मह्यमेव वाजप्रसवीयम् जुहवन् वाजप्रसवीयमिति वाजा प्रसवीयम् जुहवन्निति इति तस्मादग्नये वाजप्रसवीयम् जुह्वति वाजप्रसवीयमिति वाजा प्रसवीयम् जुह्वति यद्वाजप्रसवीयम् जुहोति वाजप्रसवीयमिति वाजा प्रसवीयम् जुहोत्यग्निम् अग्निमेव तत्भागधेयेन भागधेयेनेति भागधेयेन समर्थयति अर्थयत्यथो अथो अभिषेकः अथो इत्यथो अभिषेक एव अभिषेक इत्यभिषेकः एवास्य अस्य सः स चतुर्दशभिर्जुहोति चतुर्दशभिरिति चतुर्दशभिः जुहोति ग्राम्या ओषधयः आरण्या उभयीषामवरुध्या अन्नस्य अवरुध्या इत्यवरुध्यै अन्नस्य जुहोति अन्नस्येत्यन्नस्य जुहोत्यन्नस्यावरुध्यै अन्नस्येत्यन्नस्य अवरुध्या औदुम्बरेण अवरुध्या इत्यवरुध्यै औदुम्बरेण स्रुवेण जुहोति ऊर्ध्वै वा उदुम्बरः ऊर्गन्नम् अन्नमूर्जा ऊर्जैव अस्मा ऊर्जमन्नम् अन्नमव अवरुन्धेऽग्निः अग्निर्वै देवानाम्
अग्निचित् अभिषिक्त इत्यभिषिक्तः अग्निचिन्मनुष्याणाम् अग्निचिदित्यग्निचित् मनुष्याणाम् तस्मादग्निचित् अग्निचिद्वर्षति अग्निचिदित्यग्निचित् वर्षति न धावेदवरुद्धम् अवरुद्धगो हि अवरुद्धमित्यवरुद्धम् यस्य अस्यान्नम् अन्नमन्नम् अन्नमिव इव खलु वै वरुषम् उपावर्तेतान्नाद्यम् आवर्तेत अन्नाद्यमेव अन्नाद्यमित्यन्नाद्यम् उपावर्तते नक्तोषासा उपावर्तत आवर्तते नक्तोषासेति इति कृष्णायै श्वेतवत्सायै पयसा श्वेतवत्साया इति श्वेतवत्सायै पयसा जुहोत्यह्ना अन्नैव अस्मै रात्रिम् प्रदापयति रात्र्याः अहोरात्रे इत्यः रात्रे एवास्मै प्रत्येकामम् अन्नाद्यम् दुहाते अन्नाद्यमित्यन्नाद्यम् दुहाते राष्ट्रभृतः दुहाते इति दुहाते राष्ट्रभृतो जुहोति राष्ट्रभृत इति राष्ट्रभृतः जुहोति राष्ट्रमेव अवरुन्धे षड्भिर्जुहोति षड्भिरिति षड्भिः जुहोति षड्वै वा ऋतवः ऋतुष्वेव एव तिष्ठति भुवनस्य पदविधि इति रथमुखे पञ्च रथमुख इति रथमुखे आहुतिर्जुहोति आहुतिरित्याहुतिः जुहोति वज्रो वै रथो वज्रेणैव एव अभिजयति जयत्यग्निचितम् अग्निचितगुंह अग्निचितमित्यग्निचितम् हवै वा अमुष्मिल्लोके वातः वातोभिः अभिभवते तवते वातनामानि जुहोति वातनामानीति वातनामानि जुहोत्यभिः एनममुष्मिल्लोके वातः पवते त्रीणि जुहोति त्रय इमे
इमे लोकाः लोका एभ्यः एभ्य एव लोकेभ्यः लोकेभ्यो वातम् वातमव अवरुन्धे रुन्धे समुद्रः समुद्रोऽसि असि नभस्वानिति इत्याह आहैतत् एतद्वै वै वातस्य रूपम् रूपको रूपेणैव एव वातमव अवरुन्धे रुन्धेऽञ्जलिना जुहोतिना न हि अन्यथाहुतिः आहुतिरवकल्पते आहुतिरित्याहुतिः अवकल्पत इत्यवकल्पते श्रियः कान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरि ओम्।